अहं रुद्रेभिर्वसुभिश्चराम्यहमादित्यैरुत विश्वदेवैः। अहं मित्रावरुणोभाभिभर्म्यहमिन्द्राग्नि अहमश्विनोभा। अहं सोमामाहनसं बिभर्म्यहं त्वष्टारमुत पूषणं भगम्। अहं दाधामि द्रवीणं हविष्माते सुप्राव्ये यजामानाय सुन्वते। अहं राष्ट्रे सङ्गमानी वसूनां चिकितुषी प्रथमा यज्ञियानाम्। तां मा देवा व्यादधुः पुरुत्रा भूरिस्थात्रां भूर्या पेषयन्ते। मया सो अन्नामत्ति यो विपश्याति यः प्राणीति य ईं शृणोत्युक्तम्। अमन्त ओमान्त उपक्षियन्ति श्रुधि श्रोतश्रद्धिवं ते वदामि। अहमेव स्वयमिदं वादामि जुष्टं देवेभिरुतमानुषेभिः। यं कामयेतं तामुग्रं कृणोमि तं ब्रह्माणं तमृषिं तं सुमेधाम्। अहं रुद्राय धनुरातानोमि ब्रह्मद्विषेशरावेहन्तवावो। अहं जनाय समदं कृणोम्यहं द्यावा पृथिवी आविवेश। अहं सुवे पितरामस्य मूर्धन्मम योनिरप्स्वा अन्तः सामुद्रे। ततो वितिष्ठे भुवनानुविश्वोत्तामोन्द्यां वर्ष्मणोपस्पृशामि। अहमेव वाता इव प्रवाम्यारभामाना भुवानानि विश्वा। परो दिवा परयेना पृथिव्यैतावाति महिना सम्बभूव। ॐ शान्तिः शान्तिः शान्तिः।